श्रीमद् वाल्मीकि रामायणं अरण्यकाण्डं एकादशः सर्गः दण्डकां प्रकामन्दाश्रतिः पञ्चाप्सरो नाम्नि तीर्थे अतोद्यवादकादर्शने अप्यन्तर्जले मञ्जुषीञ्जतयुतकाकलीमाकर्ण्य किमेतदिति कञ्चन मुनिं पृच्छन् शृण्वंश वृत्तमग्रतः प्रस्थितः प्राप्तमुनिमण्डलः प्रत्याश्रमं त्रिचतुर्मासनिवासेन दशवत्सरानतीय अतीत्य पुनः सुतीक्ष्णाश्रमं प्राप्तो अगस्त्यदर्शनोत् कस्तं प्रत्यगस्त्याश्रम प्रापकर्मार्गं पप्रच्छोषित्वा चैकां रात्रिमुपदिष्टमार्गो वातापि प्लव उपाख्यानं लक्ष्मणाय कथयन् अगस्त्य भ्रातुराश्रमं प्राप्तस्तमभिवाद्येषि अभिवाद्योषित्वा चैकां वसतिं प्रस्थितौ विन्ध्यनिरोधक अगस्त्यप्रभाव श्रावयन् आश्रमान्तिकं प्राप्तः स्वागमनं मुनये निविवेदयिषुर् लक्ष्मणं प्रेषयति. अगतः प्रययौ रामः सीतामध्येषु शोभना पृष्टतस्तु धनुष्पाणिर्लक्ष्मणोऽनुजगामः तौ पश्यमानौ विविधान् शैलप्रस्थान् वनानि च नदीश्च विविधा रम्या जग्मतुः सह सीतया सारसांश चक्रवाकांश नदीपुलिनचारिणः सरांसि च स पद्मानि सुतानि जलजैः खगैः यतशब्दांश पृषता मदोन्मत्तन् विषानिनः महिषांश वराहांश गजांश द्रुमवैरिणः ते गत्वा दूरमध्वानं लब्धं लम्भमाने दिवाकरे तदृशुः सहिता रम्यं तटाकं योजनायुतं पद्मपुष्करसंवाधं राजयूतैरलङ्कृतं सारसैहिंसकादम्बैः सङ्कुलम् जलजातिभिः प्रसन्नसलिले रम्ये तस्मिन् सरसि शुश्रुवे गीतवादित्र निर्घोषो न तु कश्चन दृश्यते ततः कौतूहलाद्रामो लक्ष्मणश्च महारथः मुनिं धर्मभृतं नाम प्रष्टुं समुपचक्रमे इदमत्यद्भुतं श्रुत्वा सर्वेषां नो महामुने कौतूहलं महज्जातं किमिदं साधु कथ्यताम् वक्तव्यं यदि चेद्रे विप्र नाति गुह्यमपि प्रभो तेनैव मुक्तो धर्मात्मा राघवेन मुनिस्तदा प्रभावं सरसक्षिप्रम् आज्ञयातु मुपचक्रमे इदं पञ्चाप्सरो नाम तटाकं सार्वकालिकम् निर्मितं तपसा राम मुनिना माण्डकर्णिना निर्मितं तपसा राम मुनिना माण्डकर्णिना सहिते मे तपस् तीव्रं माण्डकर्णिर्महामुनिः दशवर्षसहस्राणि वायुभक्षो जलाशये ततः प्रव्यतिता सर्वे देवासाग्निपुरोगमाः अब्रुवन् वचनं सर्वे परस्परसमागताः अस्माकं कस्यचित् स्थानं येष प्रार्थयते मुनिः इति संविघ्नमनसः सर्वे तत्र दिवौकसः ततः कर्तुं तपो विघ्नं सर्वदेवैर्नियोजिताः प्रधानाप्सर पञ्च विद्युच्चलितवर्चसः अप्सरो
सरतस्तस्ताभिर् मुनिर्दृष्ट परावरः नीतो मदन पश्यत्वं देवानां कार्यसिद्धये ताश्चैवाप्सरसः पञ्च मुने पत्नीत्वमागताः तटाके निर्मितं तासां तस्मिन्नन्तर्गहतम् अन्तर्हितं गृहम् तत्रैवाप्सरसः पञ्च निवसन्त्यो यथा सुखं रमयन्ति तपोयोगान् मुनिं यौवनमास्थितं तासां स्त्रीडमानामेष वादित्र निःस्वनः श्रूयते भूषणोन्मिश्रो गीतशब्दो मनोहरः आश्चर्यमिति तस्यैतद्वचनं भावितात्मनः राघवः प्रतिजग्राह सह भ्रात्रा महायशाः एवं कथयमानस्स ददर्शाश्रम मण्डलम् कुशाचीरपरिक्षिप्तं बाह्यालक्ष्म्या समावृतं प्रविश्य सह वैदेह्या लक्ष्मणेन च राघवः उवास मुनिभिः सर्वैः पूज्यमानो महायशाः तदा तस्मिन् स काकुस्थः श्रीमत्याश्रममण्डले उषित्वा स सुखं तत्र पूज्यमानो महर्षिभिः जगामचाश्रमांस्तेषां पर्यायेन तपस्विनां येषा मुषितवान् पूर्वं सकाशे स महास्त्रवित् क्वचित् परिदशान् मासानेकसं संवत्सरं क्वचिच्च चतुरो मासान् पञ्चषट्च परान् क्वचित् अपरत्रधिकान् मासान् धर्मदिकं क्वचिद् त्रीन्मासानष्टमासांश राघवो न्यवसत् सुखं तत्र संवसतस्तस्य मुनीनामाश्रमेषु वै रमत्तश्राचानुकूल्येन ययुः संवत्सरादश परिसृत्य च धर्मज्ञो राघवः सह सीतया सुतीक्ष्णस्याश्रमपदं पुनरेवाजगामः सतमाश्रममागम्य मुनिभिः परिपूजितः तत्रापि न्यवसद् रामः किञ्चित् कालमरिन्दमः अथाश्रमस्थो विनयात् कदाचित्तं महामुनिम् उपासीनः स काकुत्स्थः सुतीक्ष्णमिदमब्रवीत् अस्मिन्नरण्ये भगवन्नगस्त्यो मुनिसत्तमः वसतीति मया नित्यं कथाः कथयतां श्रुतं न तु जानामि तं देशं वनस्यास्य महत्तया कुत्राश्रमपदं रम्यं महर्षेस्तस्य धीमतः प्रसादार्थं भगवतः सानुजः सह सीतया अगस्त्यम् अभिगच्छेयम् अभिवादयितुं मुनिं मनोरथो महानेश हृदि सम्परिवर्तते यदहं तं मुनिवरं शुश्रूषेशयमपि स्वयम् इति रामस्य स मुनिः श्रुत्वा धर्मात्मनो वचः सुतीक्ष्णस् प्रत्युवाचेदं प्रीतो दशरथात्मजम् अहमप्येतदेतेव त्वां भक्तुकाम सह लक्ष्मणम् अगस्त्यम् अभिगच्छेति सीतया सह राघव दिष्ट्या त्विदानीम् अर्थे अस्मिन् स्वयमेव ब्रवीषित माम् अयमाख्यामि ते राम यत्रागस्त्यो महामुनिः योजनान्याश्रमात् याहि चत्वारि वै ततः दक्षिणेन महाश्रीमान् अगस्त्य भ्रातुराश्रमः स्थलीप्रायवनोद्देशे पिप्पलीवनशोभिते बहुपुष्पफले रम्ये नानाविहगनादिते
पद्मिन्यो विविधास्तत्र प्रसन्नसलिला सलिलाशयाः हंसकारण्डवाकीर्णाः चक्रवाकोपशोभिताः तत्रैकां रजनीं व्युष्य प्रभाते रामगम्यतां दक्षिणां दिशमास्थाय वनखण्डस्य पार्श्वतः तत्रागस्त्याश्रमपदं गत्वा योजनमन्तरं रमणीये वनोद्देशे बहुपादपशोभितः बहुपादशोभिते रंस्यते तत्र वैदेही लक्ष्मणश्च त्वया सह सहिरम्यो वनोद्देशो बहुपादपसंयुतः यदि बुद्धिः कृता द्रष्टुम् अगस्त्यं तं महामुनिम् अद्यैव गमने बुद्धिं रोचयस्व महामते इति रामो मुनिः श्रुत्वा सह भ्रात्राभिवाद्य च प्रतस्ते गस्त्यमुद्दिश्य सानुगः सह सीतया पश्यन् वनानि चित्राणि पर्वताशाभ्रसन्निभान् सरांसि सरितश्चैवं पतिस्मार्गवशानुगान् सुतीक्ष्णेनोपदिष्टेन गत्वा तेन पथा सुखम् इदं परमसंहृष्टो वाक्यं लक्ष्मणमब्रवीत् एतदेवाश्रमपदं नूनं तस्य महात्मनः अगस्त्यस्य मुनेर्भ्रातुर्दृश्यते पुण्यकर्मणः यथा हेमिव न स्यास्य ज्ञाताः पतिसहस्रशः सन्नता फलभारेण पुष्पभारेण च द्रुमाः पिप्पलीनां च पक्वानां वनादस्मादुपागतः गन्धोऽयं पवनोच्छिप्तः सहसा कटुकोदयः तत्र तत्र च दृश्यन्ते संक्षिप्ताः काष्ठसञ्चयाः लूनाश्च परिदृश्यन्ते दर्भावैदूर्य वर्चसः एतच्च वनमध्यस्थं कृष्णाभ्रशिखरोपमम् पावकस्याश्रमस्तस्य धूमाग्रं सम्प्रदृश्यते विविक्तेषु च तीर्थेषु कृतस्नानाद्विजातयः पुण्योपहारं कुर्वन्ति कुसुमैः स्वयमर्जितैः ततः सुतीक्ष्णवचनं यथा सौम्यमया श्रुतम् अगस्त्यस्याश्रमो भ्रातुर् नूनमेष भविष्यति निगृह्य तरसा मृत्युं लोकानां हितकाम्यया यस्य भ्रात्रा कृतेयं दिक्षरण्या पुण्यकर्मणा इहैकदाखिल क्रूरो वातापिरपि चेल्वलः भ्रातरौ सहिता वास्तां ब्राह्मणाग्नौ महासुरौ धारयन् ब्राह्मणं रूपं मिल्वलस् संस्कृतं वदन् आमन्त्रयति विप्रांस श्राद्धमुद्दिश्य निर्गृणः भ्रातरं संस्कृतं कृत्वा ततस्तमेष रूपिणं तान् द्विजान् भोजयामास श्राद्धदृष्टेण कर्मणा ततो भुक्तवतां तेषां विप्राणामिल्वलो ब्रवीत् वातापे निष्क्रमस्वेति स्वरेण महता वदन् ततो भ्रातुर्वच श्रुत्वा वातापिर्मेष वन्नदन् भित्त्वा शरीराणि ब्राह्मणानां विनिष्पतत् ब्राह्मणानां सहस्राणि तैरेवं कामरूपिभिः विनाशितानि संहत्य नित्यशः पिशिताशनैः अगस्त्येन तदा देवैः प्रार्थितेन महर्षिणा अनुभूय किल श्राद्धे भक्षितः स महासुरः ततः सम्पन्नमित्युक्त्वा दत्त्वा हस्तेव अवनेजनं भ्रातरं निष्क्रमस्वेति इल्वलः समभाषत स तदा भाषमाणं तु भ्रातरं विप्रधातिनम् अब्रवीत् प्रहसन् धीमान् अगस्त्यो मुनिसत्तमः कुतो निष्क्रमितुं शक्तिर्मया जीर्णस्य रक्षसः भ्रातुस्तु मेषरूपस्य गतस्य यमसाधनम् अतस्
अतस्य वच श्रुत्वा भ्रातुर्निधन संश्रितं प्रदर्शयितु मारोभे मुनिं क्रोधाशनिशाचरः सोऽभ्यद्रवन् द्विजेन्द्रन्तु मुनिना दीप्ततेजसा चक्षुषा अनलकल्पेन निर्दग्धो निधनं गतः तस्यायमाश्रमो भ्रातुस्तटाकवनशोभितः विप्रानुकम्पया येन कर्मेदं दुष्करं कृतं एवं कथयमानस्य तस्य सौमित्रिणा सह रामस्यास्तङ्गतः सूर्यः सन्ध्याकालोऽभ्यवर्तत उपास्य पश्चिमां सन्ध्यां सह भ्रात्रा यथाविधि प्रविवेशाश्रमपदं तं ऋषिं चाभ्यवादयत् सम्यक् प्रतिगृहीतस्य मुनिना तेन राघवः न्यवसत्तां निशामेकां प्राश्य मूलफलानि च तस्यां रात्र्यां व्यतीतायां मुदिते रविमण्डले भ्रातरं तमगस्त्यस्य आमन्त्र्यत राघवः अभिवादये त्वां भगवन् सुखमस् मस्युषितो निशाम् आमन्त्रये त्वां गच्छामि गुरुं ते द्रष्टुमग्रजं गम्यतामिति तेनोक्तो जगाम रघुनन्दनः यतोधिष्ठेन मार्गेण वनं तच्चावलोकयन् नीवारान् पनसान् चालान् वञ्जुलांस्ति निशांस्तथा चिरिबिल्वान् मधुकांश बिल्वानथ छिन्दुकान् पुष्पितान् पुष्पिताग्राभिर्लताभिर् उपशोभितान् ददश राम शतशस्तत्र कान्तारपादपान् हस्तिहस्तैर्वृमिद वृमिदितान् वानरैरुपशोभितान् मत्तैः शुकनिसङ्घैश्च शतशश प्रतिनादितान् ततो अब्रवीत् समीपस्थं रामो राजीवलोचनः पृष्ठतोऽनुगतं वीरं लक्ष्मणं लक्ष्मीवर्धनम् स्निग्धपत्रा यथा वृत्त वृक्षा यथा क्षान्ता मृगा द्विजाः आश्रमो नातिदूरस्थो महर्षेर्भवितात्मनः अगस्त्य इति विख्यातो लोके स्वेनैव कर्मणा आश्रमो दृश्यते तस्य परिश्रान्तश्रमापापहः प्राज्य धूमाकुलन् अश्वी अश्चीरा चीरमाला परिष्कृतः प्रशान्त मृगयूतश्च नानाशकुनिनादितः निगृह्य तरसा मृत्युं लोकानां हितकाम्यया दक्षिणा दिक्कृता येन शरण्या पुण्यकर्मणा तस्येदमाश्रमपदं प्रभावाद्यस्य राक्षसैः दिह्यं दक्षिणात्रासा दृश्यते नोपबुध्यते यदा प्रभृति चाक्रान्ता दिघियं पुण्यकर्मणा तदा प्रभृतिनैर्वैराः प्रशान्ता रजनीचराः नाम्ना चेयं भगवतो दक्षिणा दिक्प्रदक्षिणा प्रतिता त्रिषु लोकेषु दर्दर्शा क्रूरकर्मभिः मार्गं निरोद्धुं सततं भास्करस्याचलोत्तमः सन्देशं पालयन् सत्तस्य विन्ध्यशैलो न वर्धते अयं दीर्घायुषस्तस्य लोके विश्रुतकर्मणः अगस्त्य आश्रमश्रीमान् विनीतमृगसेवितः एष लोकाच्छितः साधुर्हिते नित्यं रतस्सताम् अस्मानधिगतानेष श्रेयसा योजयिष्यति आराधयिष्याम्
आराधयिष्यामि यत्राहम् अगस्त्यं तं महामुनिं शेषं च वनवासस्य सौम्यं वस्याम्यहं प्रभो अत्र देवास गन्धर्वा सिद्धाश्च परमर्षयः अगस्त्यं नियताहारा सततं पर्युपासते नात्र जीविन्मृषावादी क्रूरो वा यदि वा शठः नृशंसः पापवृत्तो वा मुनिरेष तथा विदः अत्र देवाश्च यक्षाश्च नागाश्च पतगैः सह वसन्ति नियताहारा धर्ममाराधयिष्णवः अत्र सिद्धा महात्मानो विमात्रैः सूर्यसन्निभैः त्यक्त्वा देहान् अवैर देहः स्वर्याता परमर्षयः यक्षस्त्वमयर मरत्व अमरत्वञ्च राज्यानि विविधानि च अत्र देवाः प्रयच्छन्ति भूतैरारार्धिता शुभैः आगतास्माश्रपदं सौमित्रे प्रविशाग्रतः निवेदयेह मां प्राप्तमृषये सह सीतया इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये अरण्यकाण्डे एकादशः सर्गः।